हरिः ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वस्पृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृततो शेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अतिर्यत् पश्चात् भूमिमथो पुरः तस्माज्जज्ञा सर्वहुतः संवृतं प्रकदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माज्जज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माज्जस्मादजायत तस्मादस्वा अजायन्त जे केचोभया दतः गावो जज्ञिरे तस्मा जाता अजावयः तं जद्नं बर्हिकीपोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिकयस्य जे यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तद्यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखा अग्निरजायत नाप्या आसीदन्तरिक्षगं शिष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रां तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जगिमतन्वत वसन्तोऽस्यासीदाज्यङ्ग्रीक्मैद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवा यद्दिगन्तन्वानम् अवदन् पुरुषं वसुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नाकं महिमानः यन्ति यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे त्यचतुष्टाभिदुप्रमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वात् मृत्युमेति नान्यः पन्था विज्ञिते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् सहस्रभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न तत्त्वैवं ब्राह्मणो विद्यातश्च देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातम् ईशन्निखाणा मुम्मैखाणा सर्वलोकं मैखाणा हरिः ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वस्पृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृततो शेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अतिर्यत् पश्चात् भूमिमथो पुरः तस्माज्जज्ञा सर्वहुतः संवृतं प्रकदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माज्जज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचोभया दतः गावो जज्ञिरे तस्मा जाता अजावयः तं जद्नं बर्हिकीपोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिकयस्य जे यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तद्यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखा अग्निरजायत नाप्या आसीदन्तरिक्षगं शिष्णोद्यौः समवर्तत
पद्भ्यां भूमिर्दिशः श्रोत्रां तथा लोकान् अकल्पयन् यत्पूर्वकेण हविखा देवा जगिमतन्वता वसन्तोऽस्यासीदाज्यं ग्रीक्मैद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवा यद्दिगन्तन्वानाम् अवदन् पूर्वकं वसुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नाकं महिमानः जयन्ति यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे त्यचतुष्टाभिदुप्रमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वात् मृत्युमेति नान्यः पन्था विज्ञिते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् सहस्रभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न तत्त्वैवं ब्राह्मणो विद्यातश्च देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातम् ईशन्निखाणा मुम्मैखाणा सर्वलोकं मैखाणा हरिः ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वत्कृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृततो शेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपूरुकः स जातो अतिर्यत् पश्चात् भूमिमथो पुरः तस्माज्जज्ञा सर्वहुतः संवृतं प्रकदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माज्जज्ञा सर्वहुतरिचः सामानि यज्ञिरे छन्दागुंसि यज्ञिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचोभया दतः गावो हजनिरे तस्मा जाता अजावयः तं यद्रम्बरहिरिकीपोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिकयस्य जे यत्पुरुखं व्यददुः कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तद्यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखा दग्निरजायत नाप्या आसीदन्तरिक्षगं शिष्णो द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रां तथा लोकान् अकल्पयन् यत्पूर्वकेण हविखा देवा जगिमतन्वता वसन्तोऽस्यासीदाज्यं ग्रीक्मैद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवा यद्दिगन्तन्वानाम् अवदन् पूरुखं वसुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नाकं महिमानः जयन्ति यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे त्यचतुष्टाभिदुप्रमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वात् मृत्युमेति नान्यः पन्था विज्ञिते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् सहस्रभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न तत्त्वैवं ब्राह्मणो विद्यातश्च देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातम् ईशन्निखाणा मुम्मैखाणा सर्वलोकं मैखाणा हरिः ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वत्कृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृततो शेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्सासनानसने अभि
ततो विराड जायत विराजो अधिपूरुकः स जातो अतिर्यत् पश्चात् भूमिमथो पुरः तस्माज्जज्ञा सर्वहुतः संवृतं प्रकदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माज्जज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचोभया दतः गावो जज्ञिरे तस्मा जाता अजावयः तं जद्रम्बर हिरिकीपोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिकयस्य जे यत्पुरुखं व्यददुः कथिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदयद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखा अग्निरजायत नाप्या आसीदन्तरिक्षगं शिष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रां तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जगिमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मैद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवा यद्दिगन्तन्वानम् अवदन् पुरुखं वसुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नाकं महिमानः यन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे त्यचतुष्टाभितदुप्रमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वात् मृत्युमेति नान्यः पन्था विज्ञिते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् सहस्रभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न तत्त्वैवं ब्राह्मणो विद्यातश्च देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातम् ईशन्निखाणा मुम्मैखाणा सर्वलोकं मैखाणा हरिः ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वत्कृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृततो शेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपूरुकः स जातो अतिर्यत् पश्चात् भूमिमथो पुरः तस्माज्जज्ञा सर्वहुतः संवृतं प्रकदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माज्जज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचोभया दतः गावो जज्ञिरे तस्मा जाता अजावयः तं जद्रम्बर हिरिकीपोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिकयस्य जे यत्पुरुखं व्यददुः कथिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदयद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखा अग्निरजायत नाप्या आसीदन्तरिक्षगं शिष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रां तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जगिमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मैद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवा यद्दिगन्तन्वानम् अवदन् पुरुखं वसुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नाकं महिमानः यन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे त्यचतुष्टाभितदुप्रमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वात् मृत्युमेति नान्यः पन्था विज्ञिते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते
तस्य जोनिं परिपश्यन्ति धीरास्तस्मिन् सहस्रभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्न तस्त्वैवं ब्राह्मणो विद्यातश्च देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातम् ईशन्निखाणा मुम्मैखाणा सर्वलोकं मैखाणा हरिः ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वत्कृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृततो शेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपूरुकः स जातो अतिर्यत् पश्चात् भूमिमथो पुरः तस्माज्जज्ञा सर्वहुतः संवृतं प्रकदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माज्जज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचोभया दतः गावो हजनिरे तस्मा जाता अजावयः तं जदनम्बर हिरिकीपोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिकयस्य जे यत्पुरुषं व्यददुः कथिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तद्यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखा दग्निरजायत नाप्या आसीदन्तरिक्षगं शिष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रां तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जगिमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मैद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवा यद्दिगन्तन्वानम् अवदन् पुरुषं वसुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नाकं महिमानः जयन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे त्यचतुष्टाभिदुप्रमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वात् मृत्युमेति नान्यः पन्था विज्ञिते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य जोनिं परिपश्यन्ति धीरास्तस्मिन् सहस्रभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्न तस्त्वैवं ब्राह्मणो विद्यातश्च देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्यां वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातम् ईशन्निखाणा मुम्मैखाणा सर्वलोकं मैखाणा हरिः ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वत्कृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृततो शेषानो यदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपूरुकः स जातो अतिर्यत् पश्चात् भूमिमथो पुरः तस्माज्जज्ञा सर्वहुतः संवृतं प्रकदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माज्जज्ञा सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचोभया दतः गावो हजनिरे तस्मा जाता अजावयः तं जदनम्बर हिरिकीपोक्षन् पुरुषं जातमग्रतः
तेन देवा अयजन्त साध्यारिकयस्य जे यत्पुरुखं व्यददुः कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तद्यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाप्या आसीदन्तरिक्षगं शिष्णो द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रां तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जगिमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मैद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवा यद्दिगन्तन्वानम् अवदन् पुरुखं वसुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेह नाकं महिमानः यन्ति यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरसाच्च